अथ श्रीसर्पसूक्तम्। ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। शिवलोके च ये सर्पाः वासुकिः प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। खाद्रवेयाश्च ये सर्पाः मातृभक्तिपरायणाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोके च ये सर्पाः तक्षको प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सत्यलोके च ये सर्पाः वासुकिना च रक्षिताः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। मलये चैव ये सर्पाः कर्कोटः प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। समुद्रतीरे ये सर्पाः जलवासिनः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सर्पसत्रे तु ये सर्पा आस्तिकेन च रक्षिताः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। पर्वतानां च ये सर्पाः धरीसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। पाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। पृथिव्यां चैव ये सर्पाः ये च साकेतवासिनः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सर्वग्रामेषु ये सर्पाः वसन्ति सर्वे स्वच्छन्दाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय।